प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी US सैन्येन निगृहीतौ भूतपूर्व वेनेस्वेला राष्ट्रपतिः निकोलास् मडुरो अस्य पत्नी सीलिया फ्लोरेसी महोदया च अमेरिकाराष्ट्रे न्यूयॉर्क देशं प्रति नीतौ आस्ताम्। हेलिकाप्टर् मार्गेण मान्हाट् नगरे आनीय उन्मादकवस्तुविषये न्यायालय विवेचनम् आरभ्येत। US सैनिकैः साकं 300 किलोमीटर् दूरं यावत् सञ्चार्य एव तौ न्यूयॉर्क नगरं प्रविष्टौ स्तः। प्रशासनशक्तिपरिवर्तनसमयं यावत् वेनेस्वेला राष्ट्रस्य नियन्त्रणं US राष्ट्रेण क्रियते इति अमेरिका राष्ट्रपतिः श्री डोनाल्ड ट्रम्प प्रस्तौति स्म। वेनेस्वेला राष्ट्रे आपातस्थितिः सञ्जाता अस्ति। उपराष्ट्रपतिः सेल्सी रोड्रिगस् कार्यवाहक राष्ट्रपतिस्थानं स्वीकृता अस्ति। बस्याने चालककर्मणि प्रवेश्य मन्दं वेनेस्वेला भूतपूर्वराष्ट्रपतेः ह्यूगो शावेस् महोदयस्य विश्वस्त अनुयायी भूत्वा क्रमेण राष्ट्रस्य परमोन्नत राष्ट्रपति स्थानं च सः अलञ्चकार। लोकेषु बृहत् तैलस्य सुवर्णस्य च केन्द्र आगर स्थानं भवति वेनेस्वेला राष्ट्रम्। अमेरिका राष्ट्रस्य तैलस्वर्णविषये सञ्जात ताल्पर्यं निकोलास् मडुरो महोदयस्य मन्त्रिस्थान आरोहणात् परं विनष्टं गतमिति प्रत्यभिज्ञातः अमेरिका सर्वकारः तं स्थानात् निष्कासितुं बहुवारं प्रयत्नं चकार च। अतः एव अतीतवर्षे नोबेल् पुरस्कारजेतारं तं पदव्याः उन्मूलयितुम् अमेरिका राष्ट्रपतिः श्री डोनाल्ड ट्रम्प यत्नं कृतवान् आसीत्। 1929 वर्षे एप्रिल् मासस्य 4 दिने अनन्तपुरी अन्ताराष्ट्रविमानपत्तनात् उन्मादकवस्तुव्यवहारे निगृहीतम् ऑस्ट्रेलिया राष्ट्रपौरं प्रकरणात् रक्षितुं निगृहीते अधोवस्थे कृत्रिमं कृतमिति आरोप्य आगस्कारिणं भूतपूर्वमन्त्रिणं श्री आण्टनी राजू महोदयं नेडुमङ्गाड् धर्माधिकारी प्रथम न्यायाधीश 3 वर्षाणि यावत् दण्डनीतिम् अदात्। अतः अस्य विधानसभा सामाजिकत्वं विनष्टमभवत्। आगामिनि 6 वर्षे निर्वाचने अस्य मत्सरार्थित्वं च न भविता। यदि अयोग्यता अस्तीति कारणात् उच्चन्यायालयेषु निर्णयं स्थगित्वा मत्सररङ्गे आगन्तुमपि अस्य न शक्यते। धन्यवादः।